Keep spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh, oh, ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम्। ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णश्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणं कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। यस्य भगवताख्या सर्वेषां भक्तिदा नृणां
स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धव भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरकर विराजित चक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं राधा सहायमति सुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavat Mahapuran session. We have reached 1, 2, 3 and we have finished first 14 chapters. Today we have to start with 15th chapter. But in the 14th chapter, I had not read verses from 15 onwards till the end. So that leaves us with just 14 verses to add on. And I think we'll just add on and do the whole chapter reading. Because instead of starting just from the 15th verse from Iti, that's where the time. So we'll just add on 14. It will take some time because the chapter is little big. But let's do it instead of starting from here. So we'll do the whole chapter's Parayan right now before we enter the 15th chapter. अथ चतुर्दशोऽध्यायः श्रीशुक उवाच निशम्य कौशारविणोपवर्णितां हरे कथां कारणसूकरात्मनः पुनः स पप्रच्छतमुद्यताञ्जलिः न चातितृप्तो विदुरो धृतव्रतः विदुर उवाच तेनैव तु मुनिश्रेष्ठ हरिणा यज्ञमूर्तिना आदिदैत्यो हिरण्याक्षः हत इत्यनुशुश्रुम तस्य चोद्धरतः क्षोणीं स्वदंष्ट्राग्रेण लीलया दैत्यराजस्य च ब्रह्मं कस्माद्धेतोरभून्मृधः मैत्रेय उवाच साधुवीरत्वया पृष्टम् अवतारकथां हरेः यत्त्वं पृच्छसि मर्त्यानां मृत्युपाशविशातनीं ययोत्तानपदः पुत्रः मुनिना गीतयार्भकः मृत्युः कृत्वैव मूर्ध्यङ्घ्रिम् आरुरोह हरेः पदम् अथात्रापीतिहासोऽयं श्रुतो मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवानामनुपृच्छतां वितेर्दाक्षायणी क्षत्रः मारीचं कश्यपं पतिम् अपत्यकामा च कमे सन्ध्यायां हृच्छयार्दिता इष्ट्वाग्निजिह्वं पयसा पुरुषं यजुषां पतिं निम्लोचत्यर्कासीनम् अग्न्यगारे समाहितम् ऋतिरुवाच एष मात्वत्कृते विद्वन् कामात्तशरासनः दुनोति दीनां विक्रम्य रम्भामिव मतङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजावतीनां भद्रं ते मय्यायुङ्क्ताम् अनुग्रहं भर्तर्याप्तोरुमानानां लोकानाविशते यशः पतिर्भवद्विधो यासां प्रजयाननुजायते पुरा पितानो भगवान् दक्षो दुहितृवत्सलः कं वृणीत वरं वत्साः इत्यपृच्छत नः पृथक् स विदित्वात्मजानान्नः भावं सन्तान भावनः त्रयोदशा ददात्तासां
यास्ते शीलमनुव्रताः अथ मे कुरु कल्याण कामं कञ्च विलोचन आर्तोपसर्पणं भूमम् अमोघं हि महीयसि इति तां वीरमारीचः कृपणां बहुभाषिणीं प्रत्याहानुनयं वाचा प्रवृद्धानङ्गकश्मलाम् एष तेऽहं विधास्यामि प्रियं भीरु यदिच्छसि तस्याः कामं न कः कुर्यात् सिद्धिस्त्रैवर्गिकी यतः सर्वाश्रमानुपादाय स्वाश्रमेण कलत्रवान् व्यसनार्णवमत्येति जलयानैर्यथार्णवम् यामाहुरात्मनोऽह्यर्थम् श्रेयस्कामस्य मानिनि यस्यां स्वधुरमध्यस्य पुमांश्चरति यस्यां स्वधुरमध्यस्य पुमांश्चरति विज्वरः यामाश्रितेन्द्रियारातीन् दुर्जया नितराश्रमैः वयं जयेम हेलाभिः तस्युन्दुर्गपतेर्यथा न वयं प्रभवस्तान् त्वाम् अनुकर्तुं गृहेश्वरि अप्यायुषा वा कार्त्स्न्येन ये चान्ये गुणगृन्धवः गृणगृद्धवः अथापि काममेतन्ते प्रजात्यैकरवाण्यलम् यथा मान्नातिवोचन्ति मुहूर्तं प्रतिपालय एषा घोरतमा वेला घोराणां घोरदर्शना चरन्ति यस्यां भूतानि भूतेशानुचराणिह एतस्यां साध्वि सन्ध्यायां भगवान् भूतभावनः परीतो भूतपर्षद्भिः वृषेणाटति भूतरात् श्मशानचक्रानिलधूलिधूम्रविकीर्णविद्योतजटाकलापः भस्मावगुण्ठामलरुक्मदेहः देवस्त्रिभिः पश्यति देवरस्ते न यस्य लोके स्वजनः परो वा नात्यादृतो नोत कश्चिद्विगर्ह्यः वयं व्रतैर्यच्चरणापविद्धाम् आशास्महे चाम्बत भुक्तभोगाम् यस्यानवद्याचरितं मनीषिणः गृह्णन्त्य विद्यापटलं बिभित्सवः निरस्तसाम्यातिशयोऽपि यस्वयं पिशाचचर्यामचरद्गतिः सताम् हसन्ति यस्याचरितं हि दुर्भगाः स्वात्मन्रतस्या विदुषः समीहितम् यैर्वस्त्रमाल्याभरणानुलेपनैः स्वभोजनं स्वात्मतयोपलालितम् ब्रह्मादयो यत्कृतसेतुपाला यत्कारणं विश्वमिदं च माया आज्ञाकरी तस्य पिशाचचर्या अहो विभूम्नश्चरितं विडम्बनम् मैत्रेय उवाच सैवं संविदिते भर्त्रा मन्मथोन्मथितेन्द्रिया जग्राहवासो ब्रह्मर्षेः वृषलीव गतत्रपा स विदित्वाथ भार्यायाः तं निर्बन्धं विकर्मणि नत्वादिष्टाय रहसि तयाथोपविवेशः अथोपस्पृश्य सलिलं प्राणानायम्य भाग्यतः ध्यायन् जजाप विरजं ब्रह्मज्योतिः सनातनं दितिस्तु व्रीडिता तेन कर्मावद्येन भारत उपसङ्गम्य विप्रर्षिम् अधो मुख्यभ्यभाषत दितिरुवाच मामे गर्भमिमं ब्रह्मन् भूतानां वृषभोऽवधीत् रुद्रः पतेहि भूतानां यस्याकरवमौहसम् नमो रुद्राय महते देवायोग्राय मीढुषे शिवाय धृतदण्डाय मन्यते स नः प्रसीदतां भामः भगवानुर्वनुग्रहः व्याधस्याप्यनुकम्प्यानां स्त्रीणां देवः सदीपतिः मैत्रेय उवाच स्वसर्गस्याशिषं लोक्याम् आशासानां प्रवेपतीं निवृत्तः सन्ध्या नियमः
आर्यामाह प्रजापतिः कश्यप उवाच अप्रायत्यादात्मनस्ते दोषान् मुहूर्तिकादुत मम निदेशातिचारेण देवानां चातिहेलनात् भविष्यतस्तवा भद्रौ अभद्रे जाठराधमौ लोकान् सपालां स्त्रींश्चण्डी मुहुराक्रन्दयिष्यतः प्राणिनां हन्यमानानां दीनानां कृतागसा स्त्रीणां निगृह्यमाणानां कोपितेषु महात्मसु तदा विश्वेश्वरः क्रुद्धः भगवान् लोकभावनः हनिष्यत्यवतीर्यासौ यथाद्रीं शतपर्वधृक् दितिरुवाच वधं भगवता साक्षात् सुनाभोदारबाहुना आशासे पुत्रयोर्मह्यं मा क्रुद्धात् ब्रह्मणाद् विभो न ब्रह्मदण्डदग्धस्य न भूतभयदस्य च नारकाश्चानुगृह्णन्ति यां योनिमसौ गतः कश्यप उवाच कृतशोकानुतापेन सद्यः प्रत्यवमर्शनात् भगवत्युरुमानाच्च भवे मय्यपि चादरान् पुत्रस्यैव तु पुत्राणां भवितैकसतां मतः गास्यन्ति यद्यशः शुद्धं भगवद्यद्यशसा समम् भगवद्यशसा समम् भगवद्यशसा समम् योगैर्हेमेव दुर्वर्णं भावयिष्यन्ति साधवः निर्वैरादिभिरात्मानं यच्छीलमनुवर्तितुं यत्प्रसादादिदं विश्वं प्रसीदति यदात्मकं सस्वदृग्भगवान् यस्य दोष्यते नन्ययादृशा स वै महाभागवतो महात्मा महानुभावो महतामहिष्ठः प्रवृद्धभक्त्या ह्यनुभाविताशये निवेश वैकुण्ठमिमं विहास्यति अलम्पटशीलधरो गुणाकरः हृष्टः परर्ध्या व्यथितो दुःखितेषु अभूतशत्रुर्जगतः शोकहर्ता नैदाघिकन्तापमिवोडुराजः अन्तर्बहिश्चामलमब्जनेत्रं स्वपूरुषेच्छानुगृहीतरूपं पौत्रस्तव श्रीललनाललामं द्रष्टा स्फुरत्कुण्डलमण्डिताननं मैत्रेय उवाच श्रुत्वा भागवतं पौत्रम् अमोदतदितेर्भृशं पुत्रयोश्च वधं कृष्णात् विदित्वा सीन्महामनाः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दितिकश्यपसंवादे चतुर्दशोऽध्यायः हरि ओम् तत्सत् everyone. Whatever was his will, we finished one parayan, which were, I think, not done before this one whole chapter. Let's get into the 15th chapter. Rajamma, we'll start with you, and those who want to volunteer, please raise your hand so that I can lock it the verses. Atha Panchadashodhyaya. In this, what happens? Sanaka and his three brothers pronounce a curse against Jaya and Vijaya. That curse story is going to come now. Rajamma. मैत्रेय उवाच मैत्रेय उवाच प्राजापत्यन्तु तत्तेजः प्राजापत्यन्तु तत्तेजः परतेजो हनन्दितिः परतेजो हनन्दितिः दधार वर्षाणि शतम् दधार वर्षाणि शतम् शङ्कमानासुरार्दनात् शङ्कमानासुरार्थनात् दनात् द अल्पप्राण लोके तेन हता लोके लोके तेन हता लोके लोकपाला हतौजसः लोकपाला हतौजसः न्यवेदयन् विश्वसृजे न्यवेदयन् विश्वसृजे आन्तव्यतिकरन् दिशाम्
व्यतिकरं दिशाम्. You can do these two. मैत्रेय उवाच प्राजापत्यन्तु तत्तेजः परतेजो हनन्दितिः दधार वर्षाणि शतं शङ्कमानासुरार्दनात् लोके तेन हता लोके लोकपाला हतौजसः न्यवेदयन् विश्वसृजे ध्वान्तव्यतिकरं दिशाम्. Maitreya resumed. Apprehending trouble to the gods at the hands of her expected sons, Diti retained in her womb for 100 years the aforesaid seed of Kashyapa, a lord of created beings, which was powerful enough to put down the enemy's strength. The brilliance of that seed, though cabined in the womb, dimmed the light of all the luminaries in the world, and the guardians of the various spheres too lost their splendor. They therefore complained to Brahma, the creator of the universe, about the spread of darkness in all directions. Maitreya uvacha prajapatyantu tattejaha paratejohanam ditihi dadhara varshani shatam shankamanasuradhanat loke tena hata loke lokapala hataujasaha nyavedayan vishvasrije Dhvantavyathikaram disham. 6, 7. So we'll do 5 verses. So next 3 verses you will do more. Okay. Deva uchuhu देवावूचुः tama etadvibho vetha तमयेतद्विभो वेत्थ samvignayadvayam bhrisham संविघ्नायद्वयं भृशं nahyavyatam bhagavatah न ह्यव्यक्तं भगवतः kalena sprushtavartmanah कालेन स्पृष्टवर्त्मनः देवदेव जगद्धातः देवदेव जगद्धातः लोकनाथ शिखामणे लोकनाथशिखामणि परेषामपरेषां त्वम् परेषामपरेषां त्वं भूतानामसि भाववित् भूतानामसि भाववित् नमो विज्ञानवीर्याय नमो विज्ञानवीर्याय माययेदमुपेयुषे माययेदमुपेयुषे गृहीतगुणभेदाय गृहीतगुणभेदाय नमस्ते व्यक्तयोनये नमस्ते व्यक्तयोनये देवावूचुः तम एतद्विभो वेत्थ संविघ्नाय त्वयं भृशं न ह्यव्यक्तं भगवतः कालेन स्पृष्टवर्त्मनः देवदेव जगद्धातः लोकोनाथ शिखामणि परेषामपरेषां त्वं भूतानामसि भाववित् नमो विज्ञानवीर्याय माययेदमुपेयुषे गृहीतगुणभेदाय नमस्ते व्यक्तयोनये. Thank you, Rajamma. Lalitama for next 5 verses. ये त्वानन्येन भावेन ये त्वानन्येन भावेन भावयन्त्यात्मभावनम् भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनम् आत्मनि प्रोतभुवनम् परं सदसदात्मकम् परं सदसदात्मकम् तेषां सुपक्वयोगानाम् तेषां सुपक्वयोगानाम् चितश्वासेन्द्रियात्मनाम्
जितश्वासेन्द्रियात्मनाम् Jitashvas, if you do, then you'll get that tune. Ta will be a dvitva. जितश्वासेन्द्रियात्मनाम् Labdhayushmat prasadanam. लब्धयुष्मत्प्रसादानाम् Na kutaschit parabhavaha. न कुतश्चित् पराभवः Yasya vacha praja sarvaha. यस्य वाचा प्रजा सर्वाः गावस्तन्त्येव यन्त्रिताः. गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमायत्ताः. हरन्ति बलिमायत्ताः तस्मै मुख्याय ते नमः. तस्मै मुख्याय ते नमः तत्त्वं विधत्स्व शम्भूमन्. तत्त्वं वेधस्व शम्भूमन् तमसा लुप्तकर्मणाम्. तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या. अदभ्रदयया दृष्ट्या आपन्नानर्हसीक्षितुम्. आपन्नानर्हसि क्षितुम् एष देवदितेर्गर्भः. एष देवदितेर्गर्भः ओजः काश्यपमर्पितम्. ओजः काश्यपमर्पितम् काश्यप ओजः काश्यपमर्पितम् दिशस्तिमिरयन् सर्वाः. दिशस्तिमिरयन् सर्वाः वर्धतेऽग्निरिवैधसि. वर्धतेऽग्निरिवैधसि यो त्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनम् परं सदसदात्मकम् तेषां सुपक्वयोगानाम् जितश्वासेन्द्रियात्मनाम् लब्धयुष्मत्प्रसादानाम् न कुतश्चित् पराभवः यस्य वाचा प्रजाः सर्वाः गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमायत्ताः तस्मै मुख्याय ते नमः तत्त्वं विधत्स्व शम्भूमः तमसा भूमः no, not भूमः, भूमन्. तत्त्वं विधत्स्व शम्भूमन् Correct. तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या आपन्नानर्हसि क्षितुम् एव देवदितेर्गर्भः एष एष देवदितेर्गर्भः ओजः काश्यपमर्पितम् दिशस्तिमिरयन् सर्वाः वर्धतेऽग्निरिवैधसि. Yes. Thank you, Lalitama. The god said, "You must be knowing, O Lord, about this gloom of which we are very much afraid. We are sure nothing is hidden from you, inasmuch as the range of your knowledge is unaffected by time. O God of gods, O maker of the universe, O crest jewel of the guardians of all spheres, you know the mind of all living beings, big and small. Hail, hail to you, whose strength is knowledge, and who have assumed this four-faced form, as well as the quality of Rajas by your own Maya, playful nature, your cause being unknown. All the worlds are woven into you. Nay, the whole of this universe, consisting of both cause and effect, is your body. Really speaking, however, you are beyond all this. They who contemplate on you, the creator of all jivas, with exclusive devotion, having controlled their breath, senses, and mind, and whose yoga, the effort of self-realization, has ripened, cannot meet with discomfiture from any quarter, since they have secured your grace. Governed by your word, the Vedas, even as oxen are controlled by a rope,
All created beings bear offerings to you by performing their respective duties, subject to your control. Therefore, hail to you, the chief controller of all, even as the vital breath controls all other organs of the body. People have failed to perform their duties because of this darkness, which has rendered it impossible for them to distinguish between night and day. Kindly do that which is good to them, and be pleased to regard us who are in great affliction with an eye expressing abundant compassion, O infinite Lord. Enveloping all the quarters in the darkness, the seed of Kashyapa placed in Diti's womb is developing as fire thrown in a pile of firewood. देवा ऊचुः तमएतद्विभो वेत्थ संविघ्नाय द्वयं भृशं न ह्यव्यक्तं भगवतः कालेनास्पृष्टवर्त्मनः देवदेव जगद्धातः लोकनाथ शिखामणे परेषामपरेषां त्वं भूतानामसि भाववित् नमो विज्ञानवीर्याय माययेदमुपेयुषे गृहीतगुणभेदाय नमस्ते व्यक्तयोनये ये त्वाम्यन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनं परं सदसदात्मकं तेषां सुपक्वयोगानां जितश्वासेन्द्रियात्मनां लब्धयुष्मत्प्रसादानां न कुतश्चित् पराभवः यस्य वाचा प्रजाः सर्वाः गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमायत्ताः तस्मै मुख्याय ते नमः सत्वं विधत्स्व शम्भूमन् तमसा लुप्तकर्मणा अदभ्रदयया दृष्ट्या आपन्नान्नर्हसीक्षितुम् एष देवदितेर्गर्भः ओजः काश्यपमर्पितम् दिशस्तिमिरयन् सर्वाः वर्धतेऽग्निरिवैधसी. लताजी. Next 5 verses. मैत्रेय उवाच मैत्रेय उवाच सप्रहस्य महाबाहो सप्रहस्य महाबाहो भगवान् शब्दगोचरः भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा प्रीणन् रुचिरया गिरा ब्रह्मोवाच ब्रह्मोवाच मानसा मे सुतायुष्मत् मानसा मे सुतायुष्मत् पूर्वजाः सनकादयः पूर्वजाः सनकादयः चेरुर्विहाय सा लोकान् चेरुर्विहाय सा लोकान् लोकेषु विगतस्पृहाः लोकेषु विगतस्पृहाः एकदा भगवतः त एकदा भगवतः वैकुण्ठस्यामलात्मनः वैकुण्ठस्यामलात्मनः ययुर्वैकुण्ठनिलयम् ययुर्वैकुण्ठनिलयम् सर्वलोकनमस्कृतम् सर्वलोकनमस्कृतम् वसन्ति यत्र पुरुषाः वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः सर्वे वैकुण्ठमूर्तयः ये निमित्तनिमित्तेन ये निमित्तनिमित्तेन धर्मेणाराधयन् हरिम् धर्मेणाराधयन् हरिम् यत्र चाद्यः पुमानास्ते यत्र चाद्यः पुमानास्ते भगवान् शब्दगोचरः भगवान् शब्दगोचरः सत्वं विष्टभ्य विरजम् सत्वं विष्टभ्य विरजम् स्वानान्नो मृडयन् वृषः
स्वानान्नो मृडयन् वृषः मैत्रेय उवाच सप्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा ब्रह्मोवाच मानसा मे सुतायुष्मद् पूर्वजा सनकादयः चेरुर्विहाय सा लोकान् लोकेषु विगतस्पृहाः तये कदा भगवतः वैकुण्ठस्यामलात्मनः युयुर्वैकुण्ठनिलयम् ययुर्वैकुण्ठनिलयम् सर्वलोकनमस्कृतम् वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः ये निमित्तनिमित्तेन धर्मेणाराधयन् हरिम् यत्र चाद्यः पुमानास्ते भगवान् शब्दगोचरः सत्वं विष्टभ्य विरजम् स्वानान्नो मृडयन् वृषः. Maitreya went on, O Lord Brahma, the self-born, O mighty Amritura, to whom the above prayer was addressed, laughed at their rank ignorance in praying to him as if he were the supreme deity, and replied in sweet words to the great delight of the gods. Brahma said, we'll complete that, a whole paragraph reading, and then we'll go for the verse. My mind-born son, Sanaka, and his 3 brothers, who are the eldest of you all, went about the various worlds by air, free from attachment to them. Once upon a time, they went to the realm called Vaikuntha, of Lord Vishnu, of irresistible might, whose mind and body are purely divine, free from taint of Maya, in substance, a realm which is adored by stands at the top of all other realms. All the people living there are endowed with a form similar to that of Lord Vaikuntha himself, and it is attained by those alone who have worshipped Sri Hari through the disinterested performance of their duty. There, the most ancient person, Lord Narayana, who can be known only through the Upanishad and who is righteous personified, dwells, having assumed a form which is made of sattva and mixed with rajas, it is sattva which is purely immaterial or divine, and delighting us, his devotees. In that realm, there is an orchard called Naishreyasa, which is beatitude incarnate, as it were, and which is resplendent with trees that yield all that is desired and are laden with fruits and flowers in every season. Seated in aerial cars with their consorts, the Gandharvas of that realm sing the stories of their master, Lord Vishnu, that are capable of wiping out the sins of whole world. Even though their mind is distracted by the fragrance of Madhvi flowers, spring flowers, laden with honey and blossoming in water, they refuse to be led away by it and censure the breeze carrying the fragrance. I think I'll do the reading in the next. Let's continue so that we can accommodate more and more verses and everybody gets a chance to chant. Shobhaji, for next 5 verses, 16 to 20. Yatra Naishreyasannam यत्र नैश्रेयसन्नाम Vanam Kamadughair वनं कामदुघैर्द्रुमैः Sarvartu Shribhirvibhrajat सर्वर्तुश्रीभिर्विभ्राजत् Kaivalyamiva Murtimat कैवल्यमिव मूर्तिमत् Vaimanikasalalanascharitani yatra वैमानिकाः यत्र Gayanti lokashamalakshapanaani bhartuhu गायन्ति लोकशमलक्षपणानि भर्तुः Antarjalenu vikasan madhumadhaveenam
अन्तर्जलेऽनुविकसन् मधुमाधवीना गन्धेन खण्डितधियोऽप्यनिलं क्षिपन् गन्धेन खण्डितधियोऽप्यनिलं क्षिपन्तः गन्धेन खण्डितधियोऽप्यनिलं क्षिपन्तः पारावतान्यभृतसारसचक्रवाक दात्यूह हंस शुकतीर्तिरिबर्हिणान्यः So पारावतानि पारावतान्यभृत सारस चक्र वाक दात्यूह हंस शुक तित्तिरि बर्हिणान्यः पारावतान्यभृतसारसचक्रवाकदात्यूह हंसशुक तित्तिरिबर्हिणायः Perfect. कोलाहलो विरमते चिरमात्रमुच्चैः कोलाहलो विरमते चिरमात्रमुच्चैः भृङ्गाधिपे हरिकथामिव गायमाने भृङ्गाधिपे हरिकथामिव गायमाने मन्दारकुन्दकुरबोत्पलचम्पकार्णपुन्नागनागबकुलाम्बुजपारिजाताः. So first were all those birds. Now are all the flowering plants. Mandara kunda kuraba utpala is the lotus. Champaka arna punnaga नाग बकुल आम्बुज पारिजातः. So मंदार कुंद कुरबोत्पल चंपकार्ण पुन्नाग नाग बकुलाम्बुज पारिजातः. मन्दारकुन्दकुरबोत्पलचम्पकार्णपुन्नागनागबकुलाम्बुज पारिजाताः. Very sweet. गन्धेर्चिते तुलसिकाभरणेन तस्याः गन्धेर्चिते तुलसिकाभरणेन तस्याः यस्मिंस्तपस्सु मनसो बहुमानयन्ति यस्मिंस्तपस्सु मनसो बहुमानयन्ति यत्सङ्कुलं हरिपदानतिमात्रदृष्टैः यत्सङ्कुलं हरिपदानतिमात्रदुष्टैः दृष्टैः यत्सङ्कुलं हरिपदानतिमात्रदृष्टैः Correct. वैदूर्यमारकत हेममयैर्विमानैः वैदूर्यमारकत हेममयैर्विमानैः येषां बृहत्कटितटास्मितशोभिमुख्यः येषां बृहत्कटितटास्मितशोभिमुख्यः कृष्णात्मनान्नरज आदधुरुत्स्मयाद्यैः कृष्णात्मनान्नरज धुरुत्स्मयाद्यैः Correct, huh? कृष्णात्मनां नरज आदधुरुत्स्मयाद्यैः कृष्णात्मनान्नरज आदधुरुत्स्मयाद्यैः. Correct. So these 16 to 20. यत्र नैश्रेयसन्नाम वनं कामदुद्घैर्द्रुमैः सर्वतुश्रीभिर्विभ्राजन् कैवल्यमिव मूर्तिमत् वैमानिकासललनाश्चरितानि यत्र
यत्र गायन्ति लोकशमलक्षपणानि भर्तुः अन्तर्जलेनु विकसन् मधुमाधवीनां गन्धेन खण्डितधियोऽप्यनिलं क्षिपन्तः पारावतान्यभृतसारसचक्रवाकदात्यूहहंसशुकतित्तिरि बर्हिणायः कोलाहलो विरमते चिरमात्रमुच्चैः भृङ्गाधिपे हरिकथामिव गायमाने मन्दारकुन्दकुरबोत्पलचम्पकार्न पुन्नागनागबकुलाम्बुजपारिजाताः गन्धेर्चिते तुलसिकाभरणेन तस्याः यस्मिंस्तपः सुमनसो बहुमानयन्ति यत्सङ्कुलं हरिपदानतिमात्रदृष्टैः वैदूर्यमारकतहेममयैर्विमानैः येषां बृहत्कटितटास्मितशोभिमुख्यः कृष्णात्मना नरज आदधुरुत्स्मयाद्यैः आदधुः उत्स्मयाद्यैः कृष्णात्मना नरज आदधुरुत्स्मयादैः Yes. Thank you, Shobhaji. Please see. Nikhilaji, next slide, 21 to 25. Shri Rupini Kwanayati Charanarvindam श्रीरूपिणी क्वणयति चरणारविन्दम् लीलाम्बुजेन हरिसद्मनिमुक्तदोषा लीलाम्बुजेन हरिसद्मणिमुक्तदोषा संलक्ष्यते स्फटिककुड्य उपेतहेम्नि संलक्ष्यते स्फटिककुड्य उपेतहेम्नि सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः Correct. वापीषु विद्रुमतटा स्वमलामृताप्सु वापीषु विद्रुमतटा स्वमलामृताप्सु प्रेष्यान्विता निजवने तुलसीभिरीशम् प्रेष्यान्विता निजवने तुलसीभिरीशम् अभ्यर्चति स्वलकमुन्नसमीक्ष वक्त्रम् अभ्यर्चति स्वलकमुन्नसमीक्ष्य वक्त्रम् उच्छेषितं भगवतेत्यमताङ्गयच्छ्रीः उच्छेषितं भगवतेत्यमताङ्गयच्छ्रीः यन्न व्रजन्त्यघभिदो रचनानुवादात् वादात् वादात् sorry यन्न व्रजन्त्यघभिदो रचनानुवादात् यन्न व्रजन्त्यगभितो रचनानुवादात् वादान और वादात वादात और वादान संधि Nyakara can only be a chakara. So vadan we should keep it. वादान् Yanna vrajantyagabhido rachanaanuvadan. यन्न व्रजन्त्यगभिदो रचनानुवादान् Then sh will start, not ch. Shrinvanti yenya vishayakukathamatighnihi. शृण्वन्ति येऽन्यविषयः कुकुथामतिघ्नीः
यास्तु श्रुता हतभगैर्नुभिरात्तसाराः यास्तु श्रुता हतभगैर्रुभिरात्तसाराः तां साङ्क्षिपन्त्यशरणेषु तमस्सु हन्त तांस्तान् क्षिपन्त्यशरणेषु तमस्सु हन्त येभ्यर्थितामपि च नो नृगतिं प्रपन्नाः येभ्यर्थितामपि च नो नृगतिं प्रपन्नाः ज्ञानं च तत्त्वविषयं सह धर्म यत्र ज्ञानं च तत्त्वविषयं सह धर्म यत्र नाराधनं भगवतो वितरन्त्यमुष्य नाराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विततया पतमाययाते सम्मोहिता विततया बत माययाते यच्च व्रजन्त्यनिमिषामृषभानुवृत्त्या यच्च व्रजन्त्यनिमिषामृषभानुवृत्त्या दूरेयमाह्युपरि न स्पृहणीयशीलाः दूरे यमाह्युपरि न स्पृहणीयशीलाः भर्तुर्मिथः सुयशसः कथनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः भर्तृर्मिथः भर्तृर्मिथः सुयशं sorry भर्तृर्मिथः सुयशसं भर्तुर्मिथः सुयशसः भर्तुर्मितः सुयशसः कथनानुरागकैवल्य भाष्पकलया वैक्लव्य not कैवल्य वैक्लव्य भर्तुर्मिथः सुयशसः वैकल्व्य भाष्पकलया पुलकीकृताङ्गाः वैक्लव्य बाष्पकलया पुलकीकृताङ्गाः. Okay, fine. Thank you, Nikhila ji. Radha Krishnan ji. No. Sorry? Didn't read the whole verses. Oh, yes, please go ahead. Sorry. Yes, please do it. श्रीरूपिणी क्वणयति चरणारविन्दं लीलाम्बुजेन हरिसद्मनिमुक्तदोषा संलक्ष्यते स्फटिककुड्य उपेतहेम्नि सम्मार्जतीव यदनुग्रहणीन्ययत्नः वापीषु विद्रुमतटा स्वमलामृताप्सु प्रेष्यान्विता निजवने तुलसीभिषीशम् अभ्यर्चति स्वकलमुन्न समीक्ष्य वक्त्रम् उच्छेषितं भगवतेत्यमताङ्गयच्छ्रीः With Arga, you make Vadat only. Huh? There is no Vadan. Vadat only. The only will happen over there. Yanna, when you're reading the 23rd one. Okay. Vadat. That is only correct. यन्नव्रजन्त्यघभितो रचनानुवादात् शृण्वन्ति येन्यविषयः कुकथा मतिघ्नीः यास्तु श्रुताः तबघैर्नृभिरात्तसाराः तांस्तान् क्षिपन्त्यशरणेषु मतः सुहन्तः येभ्यर्थितामपि च नो नृगतिं प्रपन्नाः ज्ञानं च तत्त्वविषयं सह धर्म यत्र नाराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विततया बत माययाते यच्च व्रजन्त्यनिमिषा वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः भर्तुर्मिथः सुयशं No, not through. Bhattur. भर्तुर्मिथः
सुयशसः कथनानुराग वैकल्व्यभाष्पकलया पुलकीकृताङ्गाः. Thank you, Nikhil. That's it. Oops. Radhakrishnan ji. Next 26 to 30. तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यम् तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यम् Correct. दिव्यं विचित्रविबुधाग्र्यविमानशोचिः दिव्यं विचित्रविबुधाग्रविमानशोचिः आपुः परामुदमपूर्वमुपेत्य योगमायाबलेन मुनयस्तदथो विकुण्ठम् आबुः परामुदमपूर्वमुपेत्य योगमायाबलेन मुनयस्ततथो वैकुण्ठम् तस्मिन्नतीत्य मुनयः षड्सज्जमानाः तस्मिन्नतीत्य मुनयः षट्सज्जमानाः कक्षासमानवयसावथ सप्तमायाम् कक्षासमानवयसावथ सप्तमायाम् देवावचक्षत गृहीत गदौ परार्घ्य केयूरकुण्डलकिरीटविटङ्कवेषौ देवावचक्षतगृहीतगतौ पराद्य केयूरकुण्डलकिरीटविटङ्कवेषौ मत्तद्विरेफवनमालिकया निवीतौ मत्तद्विरेफवनमालिकया निवीतौ विन्यस्तयासितचतुष्टयबाहुमध्ये विन्यस्तयासितचतुष्टयबाहुमध्ये वक्त्रं भ्रुवाकुटिलया स्फुटनिर्गमाभ्याम् वक्त्रं भ्रुवा कुटिलया रक्ते क्षणेन च मनाग्रभसं दधानौ रक्ते क्षणेन च मनाग्र रक्ते क्षणेन च मनाग्रभसं दधानौ मनाग्रभसं द्वार्ये तयोर्निविविशुर्मिषतोर्पृष्ट्वा द्वारे तयोर्निविविशुर्भिषतोरपृष्ट्वा पूर्वा यथा पुरटवज्रकपाटिकायाः पूर्वा यथा पुरटवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयः स्वदृष्ट्या सर्वत्र ते विषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहता विगताभिशङ्काः ये सञ्चरन्त्यविहता विगताभिशङ्काः अन्वीक्ष्य वातरशनांश्चतुरः कुमारा तान् वीक्ष्य वातरशनांश्चतुरः कुमारान् तान् दशार्धवयसो विदितात्मतत्त्वान् वृत्तान्तशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्खलयतामतदर्हणंस्तौ वेत्रेण चास्कलयतामतदर्हणांस्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ
तेजो विहस्य भगवत्प्रतिकूलशीलौ तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यं दिव्यं विचित्रविबुधाग्रय विर्मानशोचिः आबुः परां मुतमपूर्वमुपेत्य योगमायाबलेन मुनयस्तततो विगुण्डम् यस्मिन्नतीत्यमुनयः षट्सज्जमानाः कक्षासमानवयसावत सप्तमायां देवावचक्षदगृहीतगतौ परार्द्य केयूरकुण्टल किरीटविडङ्कवेशौ मत्तद्विरेफवनमालिकया निवीतौ विन्यस्तयासितचतुष्टय बाहुमध्ये वक्त्रं भ्रुवाकुटिलया स्फुटनिर्गमाभ्यां रक्ते क्षणेन च मनाग्रभसं दधानौ द्वारे तयोर्निविविशुर्भिषतोरपृष्ट्वा पूर्वा यथा पुरडवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहदा विगदाभिशङ्काः तान् वीक्ष्य वातरशनांश्चतुरः कुमारान् वृद्धान्दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्खलयतामदर्हणांस्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ Thank you, Radhakrishnan ji. Venkatesh ji. ताभ्यां निषत्स्वनिमिषेषु निषिध्यमानाः निमिषेषु निषिध्यमानाः स्वर्हत्तमाह्यपि हरेः प्रतिहारपाभ्याम् स्वर्हत्तमाह्यपि हरेः प्रतिहारपाभ्याम् ट्यून् हारपाभ्या ऊचु सुहृत् मददिदृक्षित sorry my tune तमायपि हरेः प्रतिहारपाभ्याम् ऊचु सुहृत् मदिदृक्षित भङ्गैष सुहृत् मदिदृक्षित भृङ्ग ईश कामानुजेन सह सात उपप्लुताक्षाः कामानुजेन सह सात उपप्लुताक्षाः Do this much only. ताभ्यां विशत् स्वनिमिषेषु निषिध्यमानाः स्वर्हत्तमाह्यपि हरे प्रतिहारपाभ्याम् ऊचुः सुहृत् मदिदृक्षित भृङ्ग ईश कामानुजेन सह सात उपप्लुताक्षाः मुनय ऊचुः को वामिहैत्य भगवत् परिचर्ययोच्चैः को वामिहैत्य भगवत् परिचर्ययोच्चैः तद्धर्मिणा निवसतां विषमस्वभावः
तद्धर्मिणां निवसतां विषम स्वभावः स्वभावः तस्मिन् प्रशान्तपुरुषे गतविग्रहे वा तस्मिन् प्रशान्तपुरुषे गतविग्रहे वा को वात्मवत् कुहकयोः परिशङ्कनीयः ओवात्मवत् कुहकयो परिशङ्कनीयः को वामिहैत्य भगवत्परिचर्य योचैः तद्धर्मिणां निवसतां विषमः स्वभावः स्वभाव विसर्ग सकार शुक्र तद्धर्मिणां निवसतां विषमः स्वभावः तस्मिन् प्रशान्तपुरुषे गतिविग्रहे वाम् ओवात्मवत् कुहकयोः परिशङ्कनीयः न ह्यन्तरं भगवतीह समस्तकुक्षौ न ह्यन्तरं भगवतीह समस्तकुशौ आत्मानमात्मनि नभो नभसीव धीराः मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयोऽसुरलिङ्गिनोः किम् पश्यन्ति यत्र सुरलिङ्गिनौ किम् लिङ्गिनो sorry व्युत्पादित I'll just tell it once again because I did a mistake. Pashyanti yatra yuvayo suralingino kim व्युत्पादितं ह्युदरभेदि भयं यतोऽस्य yutpaditayudara bhedi bayai yatosya nahyantaram bhagavatiha samasta pushau atma ukshau आत्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयोऽसुरलिङ्गिनो किम् उत्पादितं रुदरभेदिभयै यतोऽस्य तद्वाममुष्य परमस्य विकुण्ठभर्तुः तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्याम् कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्याम् तानितो व्रजतमन्तरभावदृष्ट्या इतौ व्रजतमन्तरभावदृष्ट्या पापीयशस्त्रय इमे रिपवोऽस्य यत्र पापीयशस्त्रय इमे रिपवोऽस्य यत्र तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्याम् लोकानितो व्रजतमन्तरभावदृष्ट्या
दृष्ट्या पापीय शस्त्रय इमे रिपवोऽस्य यत्र Sastraya ine. Okay. Thank you, Venkatesh ji. We'll stop over here for today. Next week, what we will do, we will complete the verses from 35 to 50, and then we will come to the meaning from 18 verse onwards, and then we will do the chanting. Then, whatever, if the time remains, then only we will touch the next chapter. Otherwise, we won't touch the chapter. And we will revise this chapter itself because then there is a gap coming where I will travel to Badrinath in the following week. So we will take a stance next week how much time we have left after we complete the chapter. So first we'll complete the verses, then we'll complete the meaning, and then we'll do the parayana. By that time, I think 40-45 minutes would easily go. So we may not take the next chapter in the next week so that it doesn't repeat. Yes. And yes, Bhagavad is little tougher verses are there, but we'll have to have our own alertness build up and we'll have to maintain the flow and go. Yeah, sometimes the verses get a little complicated, but it's very sweet. We have to just, to get a sweet thing, some effort is there. Rose, want to get the rose? Yeah, bear the thorns. Lotus, want to get through it? Then bear the bees. Anything that is sweet, it's a little tougher to get. So little effort, little alertness we need, and little, the flexibility of the tongue to get through the verses. But all are doing very well. Correct. Let's end it soon so that the daily Gita starts on time. It's 10:15 in Singapore. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्रीकृष्णार्पणमस्तु सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते. Hari Om everyone. Thank you for joining. See you all next week. Thank you. Hari Om. Hari Om. Thank you, Asha ji. Thank you.